गीर्वाणैरर्थ्यमानो दशमुखनिधनं कोसलेष्वृष्य शृङ्गे पुत्र्याम् इष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्र्यं तद्भुक्त्या तत्पुरन्ध्रीष्वपि तिर्षु समं जातगर्भा सुजातो रामस्त्वं लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तातवाचा मुनिगतितमनुद्वन्द्व शान्ताध्वकेतः नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मात् अस्त्रजालं मुनिवनमगमो देव सिद्धाश्रमाख्यं मारीचं द्रावयित्वा मगशिरशिशरैः अन्यरक्षांसि निघ्नन् कल्यां कुर्वन् अकल्यां पतिपदरजसा प्राप्य वैदेहगेहं बिन्दानश्चान्द्रचूडं धनुः अवनिसुताम् इन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः आरुन्धानेरुषान्धे भृगुकुलतिलके सङ्ग्रमय्यस्वतेजो याते यादोऽस्य अयोध्यां सुखमिग निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदातो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकः तव किल विहतः कैकेयाधीशपुत्र्या तादोक्त्या यादुकामो वनम् अनुजवधू संविदच्चाबधारः पौरान् आरुध्य मार्गे गुहनिलयगतः त्वं जटाचीरधारी नावासन्दीर्य गङ्गाम् अधिपदविपुनस्त्वं भरद्वाजमारात् नत्वा तद्वाक्यहेतोः अतिसुखमवसः चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखाद् स्वर्गयातं स्वतातं तप्तो तत्त्वाम्बुतस्मै निदधित भरते पादुकां मेदिनीं च अत्रिं नत्वाद गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुखदिमकलयः चारुभोश्चारभङ्गीं नत्वागस्त्यं समस्ताशरणिकर सबद्धाकृतिं तापसेभ्यः प्रत्यस्रौषि प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चाभिदत्ते पतिपितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या प्राप्ताया शूर्पणख्या मदनचलधृते अर्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासां दृष्ट्वैनां रुष्टचित्तं करमभिपतितं दूषणं च त्रिमूर्धं व्याहिंसीराशराणप्ययुतसमधिकान् तत्क्षणात् अक्षतोष्मा सोदर्या प्रोक्तवार्ता विवश दशमुखादिष्टमारीचमाया सारङ्गं सारसाक्षा पृहितमनुगतः प्रावधीर्बाणघातं तन्मायाक्रन्द निर्यापित भवदनुजां रावणस्ताम् अहार्षीत् तेनाथोऽपि द्वमन्दः
किमपि मुदमदाः तत्त्वदोपायलाभात् भूयस्तन्वीं विचिन्वन् अहृतदशमुखस्त्वद्वधूं मद्वदेनेत्युक्त्वा याते जटायौ दिवमतसुहृदप्रार्थनो प्रेतकार्यं गृह्णानं तं कबन्धं जगणित शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं वृषमुदत्यमनाः पाहि पातालयेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयमूर्ति की जय।